धाद ज्वर निदान नाम व्याख्या हस््माहुरात्रे आदर्ष ज्वरोगपति पाप्मा मृत्युरोजोशनोंदक्रोधो दक्षरध्वस रुद्रोर्धनयनोद्भव जन्मोर्मोहम सन्तापात्मापचारजः विविधैर्नामभिः क्रूरो नानायोनिषु वर्तते स जायतेष्टधा दोषैः पृथङ्मिश्रैः समागतैः आगन्तुश्च मलास्तत्र स्वैस्वैर्दुष्टा प्रदूषणैः आमाशयं प्रविश्याममनुगम्य पिधाय च ोतांसि पक्तिस्थानाच्च निरस्य ज्वलनं बहिः सहतेनाभिसर्पन्दस्तपन्दः सगलं वपु कुर्वन्दो गात्रमत्युष्णं ज्वरं निर्वर्तयन्ति ते प्रायेण तत्र स्वेदो न जायते तस्य प्राग्रूपमालस्यमरदिर्गात्रगौरवम् हस्यवैरस्य मरुजिर्जृम्भासागुलाक्षता अङ्गमर्दोऽविभागोऽल्पप्राणता बहुनिद्रता रोमहर्षो विनमनं पिण्डिगोद्वेष्टनं क्लमः हितोपदेशेषु अक्षान्ति प्रीतिरम्लपडूषणे द्वेष स्वादुषु भक्ष्येषु तथा बालेषु दृग्भृशं शब्दाग्नि शीतवादम्बुच्छायोष्णेष्वनिमित्ततः इच्छाद्वेषश्च तदनु ज्वरस्य व्यक्तता भवेत् आगम आगमापगमक्षोभमृदुदा वेदनोष्मणां वैषम्यम् तत्र तत्रांगे तास्ता स्युर्वेदनाश्चलाः पादयो सुप्तदा स्तम्भ पिण्डिगोद्वेष्टनं क्लम विश्लेष इव साद सादऊर्वोः कडीग्रहः पृष्ठं क्षोदमिवाप्नोदि निष्पीड्यत इवोदरं छिद्यन्द इव विशेषतः हृदयस्य ग्रहस्तोदः प्राजनेनेव वक्षसः स्कन्धयोर्मथनं बाह्वोर्भेदः पीडनमंसयोः अशक्तिर्भक्षणे हन्योः जृम्भणं कर्णयोः स्वनः निस्तोदशङ्खयोः मूर्ध्निवेदना विरसास्यता कषायास्यत्वमथवा मलानामप्रवर्तनं रूक्षारुणत्वगास्याक्षि नखमूत्रपुरीषता अरोचकाश्रद्धाविभागास्वेदजागराः कण्ठौष्ठशोषस्तृ शुष्कौ छर्दिकासौ विषादिता हर्षो रोमाङ्गदन्तेषु वेपथु क्षवधोर्ग्रहः भ्रम प्रलापो घर्मेच्छा विनामश्चानिलज्वरे युगपद्व्याप्तिरङ्गानां प्रलापकडुवक्त्रता नासास्यपागशीतेच्छा भ्रमो मूर्च्छा मदोरधि विट्स्रंसपित्तवमनं रक्तष्ठीवनमम्लगः पीतहरिदत्वं त्वगादिषु स्वेदो निःश्वासवैगन्ध्यम् अधितृष्णा च पितजे विशेषादरुजिर्जाड्यं स्रोतोरोधोल्पवेगदा प्रसेगो मुखमाधुर्यं हृल्लेव श्वासपीनसाः हृल्लासछर्दनं कास स्तम्भश्वैत्यं त्वगादिषु अङ्गेषु शीतपिडगास्तन्द्रोदर्दकभोद्भवे का काले यथास्वं सर्वेषां प्रवृत्तिर्वृद्धिरेव वा निदानोक्ता अनुपशयो विपरीतोपशायिता यथास्वलिङ्गसंसर्गे ज्वरसंसर्गजोऽपि च शिरो क्तिमूर्च्छावमिदाहमोहकण्ठास्यशोषारदिपर्वभेदाः उन्निद्रदा तृड्भ्रमरोमहर्षा जृम्भादिवाक्त्वं च चलाल् सपित्ताल् तापहान्यरुचिपर्वशिरोरुक् पीनसश्वसनकासविबन्धाः शीतजाड्यतिमिरभ्रमतन्द्राः श्लेष्मवादजनितज्वरलिङ्गम् शीतस्तम्भस्वेददाहव्यवस्थातृष्णाकासः श्लेष्मपित्तप्रवृत्तिः मोहस्तन्द्रा लिप्ततिक्तास्यदा च ज्ञेयं रूपं श्लेष्मपित्तज्वरस्य सर्वजो लक्षणैः सर्वैः दाहोऽत्र च मुहुर्मुहुः तद्वच्छीदं महानिद्रा दिवा जागरणं निशि सदा वा नैव वा निद्रा महास्वेदोदिनैव वा प्रवर्तनं साश्रुणि कलुषे रक्ते भुग्ने लुळितपक्ष्मणी अक्षिणी पिण्डिकापार्श्वमूर्धपर्वस्थिरुभ्रमः सस्वनौ सरुजौ कर्णौ कण्ढः शूगैरिवाचितः परिदग्धा घरा जिह्वा गुरु, गुरुस्रस्ताङ्गसन्धिदा रक्तपित्तकभष्टीवो लोलनं शिरसोदिरुक् कोढानां श्यावरक्तानां मण्डलानां च दर्शनं हृद्व्यधा मलसंसङ्ग प्रवृत्तिर्वाल्पशोदिवा स्निग्धास्यदा बलभ्रंश स्वरसादप्रलापिता दोषपाकश्चिराद् तन्द्रा प्रदतं कण्ठकूजनं सन्निपादमभिन्यासं तं ब्रूयाच्च हृदौजसं दोषे विबद्धे नष्टेऽग्नौ सर्वसम्पूर्णलक्षणः असाध्य सोऽन्यथा कृच्छ्रो भवेद् वैगल्यदोऽपि वा अन्यच्च सन्निवादोत्थो यत्र पित्तं पृथक् स्थितं त्वजि कोष्ठेधवा दाहं विदधादि पुरोनुवा वा तद्वद्वादकभौ शीतं दाहादिर्दुस्तरस्तयोः शीतादौ तत्र पित्तेन कभे स्यन्दिदशोषिते म्लगो मूर्च्छा मतस्तृष्णा च जायते दाहादौ पुनरन्दे स्युः तन्द्राष्ठीववमिक्लमाः आगन्धुरभिघादाभिषङ्गशापाभिचारतः चतुर्थात्र क्षतच्छेददाहाद्यैरभिघादजः श्रमाच्च तस्मिन् पवन प्रायो रक्तं प्रदूषयन् सव्यधाशोभवैवर्ण्यं सरुजं कुरुदे ज्वरम् ग्रहावेशौषधिविषक्रोधभीशोगकामजः अभिषङ्गाद् ग्रहेणास्मिन् अगस्माद्धासरोदने ओषधीगन्धजे मूर्च्छा शिरोरुग्वमधु क्षवः विशान मूर्छा आदि सार आस्यस्यावता दाह हृद्गताः क्रोधाल् कम्भ शिरोरुक्च प्रलापो भयशोगजे कामाल भ्रमो रुजिर्दाहो हृी निद्राधी धृदि क्षयः ग्रहादौ सन्निपातस्य भयादौ मरुदस्त्रये कोप क्रोधेवि पित्तस्य यौ तु शापाभिचारजौ सन्निपातज्वरौ घोरौ तावसह्यतमौ मदौ तत्राभिचारिकैर्मन्त्रैर्हूयमानस्य तप्यदे पूर्वञ्चेतः तदो देह ततो विस्फोटत्रिड्भ्रमैः सदाहमूर्च्छैर्ग्रस्तस्य प्रत्यहं वर्धदे ज्वरः इति ज्वरोष्टधा दृष्टः समासाद् द्विविधस्तु सः शारीरो मानसौम्यस्तीक्ष्णोऽन्तर्बहिराश्रयः प्राकृतो सामो निरामकः पूर्वं शरीरे शारीरे तापो मनसि मानसे पवने योगवाहित्वाद् शीतं श्लेष्मयुधे भवेद् दाह पित्तयुधे मिश्रं मिश्रे अन्धःसंश्रये पुनः ज्वरेऽधिगन्विकाराः स्युः अन्धक्षोभो मलग्रहः बहिरेव बहिर्वेगे तापोऽपि च सुसाध्यता वर्षाशरद्वसन्तेषु वादाद्यैः वैघृतोऽन्यः स दुःसाध्यः प्रायश्च प्राकृतो वर्षासु मारुतो पित्तश्लेष्मान्वितो ज्वरं कुर्याद् पित्तं तु शरदि तस्य चानुबलकभः तत्प्रकृत्या विसर्गा च तत्र नानशनाल् भयं कभो वसन्ते तमपि वादपित्तं भवेदनु बलवल्सु अल्पदोषेषु ज्वरः साध्योऽनुपद्रवः सर्वथा विकृतिज्ञाने प्रागसाध्य उदाहृतः ज्वरोपद्रवतीक्ष्णत्वमग्लानिर्बहुमूत्रता न प्रवृत्तिर्न सामज्वराकृतिः ज्वरवेगोऽधिगं तृष्णा प्रलापश्वसनं भ्रमः पच्यमानस्य लक्षणं जीर्णतामविपर्यासाद् सप्तरात्रं च लङ्घनाद् ज्वर पञ्चविधः प्रोक्तो मलकालबलाबलाल् प्रायशः सन्निपातेन भूयसा तु उपदिश्यते सन्तदः सतदोऽन्येद्युस्तृतीयकचतुर्थकौ धातुमूत्रशकृद्वाहिस्रोतसां व्यापिनो मलाः तापयन्तस्तनुं सर्वां तुल्यदूष्यादिवर्धिताः बलिनो स्तब्धा विशेषेण रसाश्रिताः सन्ततं निष्प्रतिद्वन्द्वा ज्वरं कुर्यु सुदुःसहम् मलान् ज्वरोष्मा धादून् वा स शीघ्रं सर्वाकारं रसादीनां शुद्ध्याशुद्ध्यापि वा क्रमाद् सप्त दश द्वादशवासरान् प्रायोनुयादिमर्यादां मोक्षाय च वधाय च इत्यग्निवेशस्य मतं हारीदस्य पुनः स्मृतिः द्विगुणासप्तमी यावत् नवम्येकादशी तथा एषा त्रिदोषमर्यादा मोक्षाय च वधाय च शुद्ध्यशुद्ध्योर्ज्वर कालं दीर्घमप्यनुवर्तते कृशानां व्याधिमुक्तानां मिथ्याहारादिसेविनाम् अल्पोऽ दोषो दोष्यादेर्लब्ध्वान्यतमतो बलं सविपक्षो ज्वरं कुर्याद् विषमं क्षयवृद्धिभाक् दोषप्रवर्तते तेषां स्वेकाले ज्वरयन् बली निवर्तते पुनश्चेषः प्रत्यनीगबलाबलः क्षीणे दोषे ज्वरः सूक्ष्मो रसादिष्वेव लीयते लीनत्वाद् कार्श्यवैवर्ण्यजाड्यादीनादधाति सः आसन्नविभृतास्यत्वाल् स्रोतसां रसवाहिनाम् आशु सर्वस्य वपुषो व्याप्तिर्दोषेण जायते सन्तदः सततस्तेन विपरीतो विपर्ययाद् विषमो विषमारम्भक्रियाकालोऽनुशङ्कवान् दोषो रक्ताश्रयः प्राय करोति सततं ज्वरम् अहोरात्रस्य स द्विः स्याद् सकृदन्येद्युराश्रितः तस्मिन् मांसवः नाळी मेदो नालीस्तृतीयके ग्राही पित्तानिलान्मूर्ध्नः तृगस्य कफपित्ततः स पृष्ठस्य अनिलकभाल् स चैगाहान्तरस्मृतः चतुर्थगो मले मेदो मज्जास्थ्यन्यतमस्थिते मज्जस्थ एवेत्यपरे प्रभावं स द्विधा कभेन जङ्घाभ्यां सपूर्वं शिरसोनिलाल् अस्थिमज्जोभयगदे चतुर्थगविपर्ययः त्र्यहाद् द्व्यहं ज्वरयदि दिनमेगन्तु दी, मुञ्जदि बलाबलेन दोषाणाम् अन्नचेष्टादिजन्मना ज्वरः स्यान्मनसस्तद्वल् कर्मणां च तदा तदा दोषदूष्यर्त्वहोरात्रप्रभृतीनां बलाज्वरः मनसो विषयाणां च कालं तं तं प्रबध्यते धातून् प्रक्षोभयन् दोषो मोक्षकाले विलीयते तदो नरश्वसन् स्विद्यन् कूजन् वमधि चेष्टते वेपते प्रलवत्युष्णैः शीतैश्चङ्गैः हतः प्रभः विसप्न्यो ज्वरवेगार्तः सक्रोध इव वीक्षते सदोषशब्दं च शकृद् द्रवं सृजति वेगवद् देहो लघुर्व्यपगतक्लममोहतापः मुखे करणसौष्ठवमव्यधत्वम् स्वेदक्षव प्रकृतियोगिमनोन्नलिप्सा कण्डूश्च मूर्ध्नि विगतज्वरलक्षणानि इति निदानस्थाने ज्वरनिदानो नाम द्वितीयोऽध्यायः